यस्यानुकारी प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः द्रुतो मल्लकच्छः सुपट्टे नृविद्धः त्रिपट्टेषु बद्ध्वालको गोपिकेशः शिखण्डेन त्रेधा शिखा शोभते सः प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः सुमुक्तावलिः रतैः शोभितांग प्रियापांग संपात नीलांग रूप मम स्वामिनी मानसोल्लासवेश प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः मुदा स्मरदन्तावलिकान्तियुक्ता त्वदीयाधरोष्ठस्य रक्ताभशोभा सदा मुह्यते गोपिकायूथमुख्या प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः हरेः पादपद्मे निवासोऽस्ति यस्याः तयैवार्चितो विजनैर्गोपिकेशः मुदा पद्ममाली च पद्मार्चिताङ्घ्रिः प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः कृपादृष्टिनिक्षेपतः पङ्कजाक्ष भवद्वासदासाः कृतार्थ भवेयुः मयिन्नस्तहस्तः सदा राधिकेशः प्रसन्नोऽस्तु मे सर्वदा द्वारकेशः कृष्ण प्रभूणां निजे नन्दगेः सुसेव्यः स आस्ते कृपादृष्टिवृष्ट्यैव तुष्टे जनेऽस्मिन् प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः दयासागरो भक्तभावैकतुष्टः निजास्यावताराश्रितेषु प्रहुष्टः अहं दोषदुष्टोऽपि दासोऽस्मि नाथ प्रसन्नोऽस्तु मे सर्वदा द्वारकेशः मया स्वामिनी पादपद्माग्रेणु भृतामस्तके तेन निर्भीतयुक्त तवाग्रे करोमि स्तुतिं प्राणनाथ प्रसन्नोऽस्तु मे सर्वदो द्वारकेशः मया वाञ्छते तत्पदाम्भोज सेवा प्रयच्छ प्रभो त्वं हि सर्वार्थदानि इति श्रीमदाचार्यदासेन पूर्णा कृता ते स्तुतिर्द्वारकेश प्रसीद ध्वनिर्नूर्पुराणां मनस्तापहारी पदन्यासप्रस्थोभिता घोषणारी व्रजानन्दकन्दस्य यस्यानुकारी प्रसन्नोऽस्तु मे सर्वदो द्वारकेश प्रसन्नो